विभन मंत्रपुष्पं पुष्पांजलिं योपां पुष्पं वेदः पुष्पवान् प्रजावान् पशुमान् भवति चंद्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेदा योपामायतनं वेदा आयतनवान् भवति अग्निर्वा अपामायतनं आयतनवान् भवति योग्नेरायतनं वेदा आयतनवान् भवति आपो वा अग्नेरायतनं आयतनवान् भवति य एवं वेदा योपामायतनं वेदा आयतनवान् भवति वायुर्वा अपामायतनं आयतनवान् भवति यो वायोरायतनं वेदा आयतनवान् भवति आपो वे वायोरायतनं आयतनवान् भवति य एवं वेदा योपामायतनं वेदा आयतनवान् भवति असो वे तपन्नपामायतनं आयतनवान् भवति यो मुष्यतपत आयतनं वेदा आयतनवान् भवति आपो वा अमुष्यतपत आयतनं आयतनवान् भवति य एवं वेदा योपामायतनं वेदा आयतनवान् भवति चंद्रमा वा अपामायतनं आयतनवान् भवति
यश्चन्द्रमस आयतनं वेद आयतनवान् भवति। आपो वै चन्द्रमस आयतनं आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। नक्षत्राणि वा अपामायतनं आयतनवान् भवति। यो नक्षत्राणामायतनं वेद आयतनवान् भवति। आपो वे नक्षत्राणामायतनं आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। परजन्यो वा अपामायतनं आयतनवान् भवति। यः पर्जन्यस्यायतनं वेद आयतनवान् भवति। आपो वे पर्जन्यस्यायतनं आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। संवत्सरो वा अपामायतनं आयतनवान् भवति। यः संवत्सरस्यायतनं वेद आयतनवान् भवति। आपो वे संवत्सरस्यायतनं आयतनवान् भवति। य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठते। ॐ राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय कुर्महे स्वमे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। कात्यायन्यै च विद्महे कन्याकुमारै च धीमहि तन्नो दुर्गा प्रचोदयात्। अञ्जनीनन्दनाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। वज्रनखाय विद्महे तीक्ष्णदृष्टाय धीमहे तन्नो नृसिंह प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहे तन्नो रुद्र प्रचोदयात्। अत्रिपत्न्यै च विद्महे दत्तमात्रै च धीमहे।
कृपा करो रानो गो तने